श्रीहनुमतिस्तोत्रम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं
वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु
सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम्। अञ्जनानन्दनं वीरं
जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षिहन्तारं वन्दे लङ्काभयङ्करं रामदूतं दयासिन्धु सत्यव्रतपरायणं भक्तप्रियं नोग्रं च मारुति प्रणमाम्यहम् श्रीहनुमत्स्तोत्रं सम्पूर्णम्।